प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं संहृनित्यम् आयुकार्मार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं संहृनित्यम् आयुकामार्थसिद्धये। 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 प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं संहृनित्यम् आयुकार्मार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं संहृनित्यम् आयुकामार्थसिद्धये। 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 गौरीपुत्रं विनायकं भक्तावासं संहृनित्यम् आयुकार्मार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं संहृनित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं संहृनित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं
गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं
भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये। प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम्
आयुकार्मार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकार्मार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकार्मार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये
प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये
प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये प्रणमे शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं सम्रे नित्यम् आयुकामार्थसिद्धये।